హాయ్ అండి వెల్కమ్ టు మై ఛానల్ వేద వాయిస్ శ్రీ వారాహిదేవి అష్టోత్తర శతనామావళి ఓం నమో వరాహ వరాహవదనాయ నమ ఓం నమో వారాహ్యై నమ వరూ నమ్మ ఓం క్రోడాననాయ నమ ఓం కోలముఖ్యై నమ జగదాయ నమ ఓం తరుణ్యై నమ ॐ विश्वेश्वर्यै नमः ॐ शङ्किन्यै नमः ॐ चक्रिण्यै नमः ॐ खड्गशूलगदाहस्तायै नमः ॐ मुसलधारिण्यै नमः ॐ हलसकादिसमायुक्तायै नमः ॐ भक्तानामभयप्रदायै नमः ॐ इष्टार्धदायिन्यै नमः ॐ गौराय नमः ॐ महाघोराय नमः ॐ महामायायै नमः ॐ वार्ताल्यै नमः ॐ जगदीश्वर्यै नमः ॐ अण्डे अण्डिन्यै नमः ॐ रुण्डे रुण्डिन्यै नमः ॐ जम्बे जम्भिन्यै नमः ॐ मोहे मोहिन्यै नमः ॐ स्तम्भे स्तम्भिन्यै नमः ॐ देवेश्यै नमः ॐ शत्रुनाशिन्यै नमः ॐ अष्टभुजायै नमः ॐ चतुर्हस्तायै नमः ॐ उन्नतभैरवाग्नस्थायै नमः ॐ कपिलालोचनायै नमः ॐ पञ्चम्यै नमः ॐ लोकेश्यै नमः ॐ नीलमणिप्रभायै नमः ॐ अञ्जनाद्रिपतिकाषाय नमः ॐ सिंहारुद्रायै नमः ॐ त्रिलोचनायै नमः ॐ श्यामलायै नमः ॐ परमायै नमः ॐ ईशान्यै नमः ॐ नील्यै नमः ॐ इन्दीवरसन्निभायै नमः ॐ कनस्थानसमुपेताय नमः ॐ कपिलायै नमः ॐ कलात्मिकायै नमः ॐ अम्बिकायै नमः ॐ जगद्धारिण्यै नमः ॐ भक्तोपद्रवनाशिन्यै नमः ॐ सुगुणायै नमः ॐ निष्कलायै नमः ॐ विद्यायै नमः ॐ नित्यायै नमः ॐ विश्ववशङ्कर्यै नमः ॐ महारूपायै नमः ॐ महेश्वर्यै नमः ॐ महेन्द्रितायै नमः ॐ विश्वव्यापिन्यै नमः ॐ देव्यै नमः ॐ पशूनामभयकारिण्यै नमः ॐ कालिकायै नमः ॐ भयदायै नमः ॐ बलिमांसमहाप्रियायै नमः ॐ जयभैरव्यै नमः ॐ कृष्णार्ग्नाय नमः ॐ परमेश्वरवल्लभायै नमः ॐ नुदायै नमः ॐ सुच्यै नमः ॐ सुरेशान्यै नमः ॐ ब्रह्मादिवरदायै नमः ॐ स्वरूपिण्यै नमः ॐ सुरानामभयप्रदाय नमः ॐ वराहदेहसम्भूतायै नमः ॐ श्रोणिवारालसे नमः ॐ क्रोदिन्यै नमः ॐ नीलास्यायै नमः ॐ शुभदायै नमः ॐ शुभवारिण्यै नमः ॐ शत्रूनां वाक्स्तम्भनकारिण्यै नमः ॐ कटिस्तम्भनकारिण्यै नमः ॐ मतिस्तम्भनकारिण्यै नमः ॐ साक्षीस्तम्भनकारिण्यै नमः ॐ ॐकस्तम्भिन्यै नमः ॐ जिह्वास्तम्भिन्यै नमः ॐ दुष्टानां निग्रहकारिण्यै नमः ॐ शिष्टानुग्रहकारिण्यै नमः ॐ सर्वशत्रुक्षयकारायै नमः ॐ शत्रुसाधनकारिण्यै नमः ॐ शत्रुविद्वेषणकारिण्यै नमः ॐ भैरवीप्रियायै नमः ॐ मन्त्रात्मिकायै नमः ॐ यन्त्ररूपायै नमः ॐ तन्त्ररूपिण्यै नमः ॐ पीठात्मिकायै नमः ॐ देवदेव्यै नमः ॐ श्रेयस्कारिण्यै नमः ॐ चिन्तितार्धप्रदायिन्यै नमः ॐ भक्तालक्ष्मीविनाशिन्यै नमः ॐ सम्पत्प्रदायै नमः ॐ सौख्यकारिण्यै नमः ॐ बाहुवाराह्यै नमः ॐ स्वप्नवाराह्यै नमः ॐ ग्लं भगवत्यै नमो नमः ॐ ईश्वर्यै नमः ॐ सर्वाराध्यायै नमः ॐ सर्वमयायै नमः ॐ सर्वलोकात्मिकायै नमः ॐ महिषनाशिनायै नमः ॐ बृहद्वारायै नमः इति श्रीवाराहीदेवी अष्टोत्तरशतनामावलिसम्पूर्णम् థ్యాంక్ యూ సో మచ్ అండి ఈ వీడియో చూసినందుకు మీకు కనుక ఈ వీడియో నచ్చితే ప్లీజ్ లైక్ చేయండి షేర్ చేయండి మరిన్ని మా వీడియోల కోసం మా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి